ओम हरि ओम सचिदानंद रूपाय विश्वोत्पत्त्यादि हेतवे तापत्राय विनाशाय श्री कृष्णाय नमः स्वाहा। स्वाहा। ओम नमो भगवते वासुदेवाय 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 नमः स्वाहा। स्वाहा। वसुदेवं देशं देवं कंसचारुमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरु स्वाहा। ओम नमो भगवते वासुदेवाय नमः स्वाहा। ओम नमो भगवते वासुदेवाय नमः स्वाहा। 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 स्वाहा। ओम जुम से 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 स्वाहा। स्वाहा। राम रामेति रामेति रमे रामे मनोरमे स्नान तत्तुल्यं राम नाम वरानने श्री रामचंद्राय नमः नमः स्वाहा। स्वाहा। राम रामेति रामेति रमे रामे मनोरमे स्नान तत्तुल्यं राम नाम वरानने श्री रामचंद्राय नमः स्वाहा। स्वाहा। श्री हनुमते नमो नमः स्वाहा। स्वाहा। श्री हनुमते नमो नमः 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 स्वाहा। ओम क्रीं कृष्ण वासुदेवाय हरि परमात्मने कृष्णासाय श्री वृंदावन स्वाहा। ओम क्रीं कृष्ण वासुदेवाय हरि परमात्मने कृष्णासाय श्री वृंदावन स्वाहा। स्वाहा। क्लीं कृष्णाय गोविंदाय गोपीजनवलाय नमः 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 स्वाहा। ओम नमो भगवते वासुदेवाय नमः स्वाहा। स्वाहा। आदौ देवी देवगजन्नं गोपी गृहे वरदं मायापूतने जीवितापहरणं श्री गोवर्धनोदाहरणं कंसाशीलनिको।